श्रीपरास श्रीमन् वेंकटनाथार्य कवितार्केसरी वेदांताचार्यवर्यो मे सन्निधत्तां सदा हृदि गजेन्द्र रक्षात्वरितं भवन्तं ग्राहैर्वाहं विषयविकुष्णः अपार विज्ञानदयानुभावम् आप्तं सदा मस्तभुजं प्रपच्ये। त्वदेकशेषाहं मनात्प्रतन्त्रः तत्पादलिप्सां दिष्टा त्वयैव सस्यमोऽष्टभुजास्पदेश सत्तामिधानमुपलम्बतोऽस्मि। स्वरूपरूपास्त्रविभूषणाढ्यैः परत्वचिन्तां त्वयि धुर्निवारां भोगो मुद्रूपक्रमतामभीप्सन् शीलाधिवारयसीव पुंसाम्। सिक्तं सरञ्जान्तरशब्दभाजां सारं च सन्तोल्य फलान्तराणां तद्धासहेतोस्त्वयि निर्विशङ्कं न्यस्यात्मनां नादभिवर्षिभारम् अभीते तोरणवर्तनीयं नाद त्वदञ्जं नैव भावयामि। भयं कुतः स्यात् त्वयि सानुकम्पे रक्षा कुतः स्यात् त्वयि जातरोषे। त्वदेकतन्त्रं कमलासहाय स्वनैव मां रक्षतुमर्हसि त्वं। त्वयं प्रवृत्तिमं कृं प्रयासैः त्वयि प्रवृत्ते मम कृं प्रयासैः। समाधिभङ्गेषु सम्पत्सु शरण्यभूते त्वयि भद्रकक्षेः अपत्रपेगे षोडमकिञ्चनोऽहं दूरादिरोहं पतं च नाथः। प्राप्ताभिलाषं दधनुग्रहान् मां पद्मानि सेव्यतो पादपद्मे आदेहतपातदपराधदूरमात्मान्तकैङ्कर्यरसं विधेयाः। प्रसन्नजनपाधेयं प्रपूसूनां रसायनं श्रेयसे जगतामेतत् श्रीमदष्टभुजाष्टकम्। शरणागतसन्त्राणत्वराधिगुणाभिभवनाः हरिणा वेङ्कटेशस्तु स्वीक्रियतामयाम्। कवितार्कसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। स्वस्ति।